एवं चतुर्दश जगन्मयतां गतस्य पातालमीश तव पादतलं वदन्ति। पादोर्ध्वदेशमविदेवरसातलं ते गुल्बद्वयं खलु महातलमद्भुतात्मन्। जङ्गे तलातलमतो सुतलं च जानु किञ्जोरुभागयुगलं वितलातले द्वे शोणीतलं जगनमम्बरमङ्गनाभिः। वक्षक्षचक्रनिलयस्तव चक्रपाणि ग्रीवामगस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम्। एवं जगन्मयगनो जगदाश्रितैरपि अन्यैर्निबद्धवपुषे भगवन् नमस्ते। त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्दयन्तांसि केशवगणा तव केशपाशागा उल्लासि चिल्लियुगलं ऋगिणस्य गेगं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे नित्येश विश्वरचना च कटाक्षमोक्षग कर्णौ दिशुष्युगलं तव नासिके द्वे लोभत्रपेज भगवन् अधरोत्तरोष्ट्रौ तारागणाक्षदशना शमनं शतंष्ट्रा। मायाविलासहसितं श्वसितं समीरो जिह्वाजलं वचनमीश शकुन्तपङ्क्तिः सिद्धादयस्वरगणाग मुखरन्ध्रमग्निः देवाभुजाग स्तनयुगं तव दर्भदेवग पृष्ठं त्वधर्मयि गदेव मनःसुधांशुगो अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षित्समुद्रनिवहाः वसनं तु सन्धे क्षेपप्रजापतिरसौ वृषणौ च मित्रग श्रोणीस्थलं मृगगणाग पतयोर्नकास्ते हस्त्युष्ट्रसैन्धवमुखाग गमनं तु कालग बिभ्रादिवर्णभवनं वदनाब्जबाहुजारूरुयुग्मचरण करुणाम्बुदेते संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं मगासुरगणोऽस्ति कुला शैलागा नाड्यत्सरित्समुदयस्तरवशरोम जीयादिदं वपुरनिर्वचनीयमीश। ईदृग्जगन्मय वपु तव गर्भभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मनेते वातालयाधिपनमोऽस्तु निरोगान्। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिल गुरो भगवन् नमस्ते।